अनादिनिधनं देवं जगत्कारणमीश्वरं प्रपद्ये सत्यसङ्कल्पं नित्यविज्ञानविग्रहम् यदीयस्तर्ककिरणैरान्तरध्वान्तसन्ततिम् सन्तस्तरन्ति भास्वन्तम् अक्षपादं नमामि तम्। श्री गुरुभ्यो नमः। हरिः ओम्। इदानीं गौतमप्रणीतानि न्यायसूत्राणि, तेषु प्रथम अध्याये प्रथम आहनिकम्। अस्मिन् आहनिके 41 सूत्राणि सन्ति। यद्यपि आहनिकविभागः सौकर्याय वर्तते, तथापि विभागात् तस्मात् विशेषज्ञानं तथा नास्ति। सामान्येन 16 पदार्थाः पूर्वनिर्दिष्टाः प्रथमसूत्रे उद्देशसूत्रमिति अथवा प्रतिज्ञासूत्रमिति निर्दिष्टाः। त एव पदार्थाः क्रमशः आख्यायन्ते इति व्याख्यायन्ते। अतः तत्क्रमेण एव पश्यामः। अत्र प्रथमं सूत्रस्य उच्चारणं करोमि। तदपरं भवन्तः सर्वे अनुच्चरन्तु एकवारम् अथवा द्विवारं स्पष्टतायै। ततः अग्रे श्वः आरभ्य सूत्राणां पुनः उच्चारणम् अभ्यासः कर्तव्यः, उच्चारणेन अभ्यासः कर्तव्यः। यतः अन्ते परीक्षा नाम भविष्यति, परीक्षा अपि भवति। अतः सूत्राणां सम्यक् उच्चारणम् एवं पदानां समन्वयः, इत्युक्ते अर्थनिश्चयः। प्रायः सूत्रेषु विषयात् उच्यमानात् अधिकं किमपि न भवेत्, केवलं पदार्थसम्बन्धेन विवरणमेव भवेत्। अतः पदार्थज्ञानं, पदार्थानां ज्ञानं भवति चेत् अग्रे सूत्रज्ञानं सरलं भवति इति सर्वेषां सूत्राणां सामान्यक्रमः। प्रथमं सूत्रं पश्यामः, यत्र अस्य ग्रन्थस्य समग्र संक्षेपः इति वक्तुं शक्यते। प्रतिज्ञासूत्रम् अथवा पदार्थ उद्देशसूत्रमिति। प्रमाणप्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्त अवयव तर्क निर्णयवाद जल्प विदंडा हेत्वाभास छलजादि निग्रह स्थानानां तत्वज्ञानात् निःश्रेयसाधिकमः। प्रमाण
सूत्रेऽस्मिन् निग्रहस्थानानाम् इति पर्यन्तं प्रमाण इति आरभ्य निग्रहस्थानानाम् इति विभक्तिपर्यन्तं षोडशपदार्थानाम् उपदेशः। प्रमाण, प्रमेय, संशय, प्रयोजन, दृष्टांत, सिद्धांत, अवयव, तर्क, निर्णय, वाद, जल्प, वितंडा, हेत्वाभास, छल, जाति, निग्रहस्थान विभक्तिरस्ति निग्रहस्थानानाम्। येषां पदार्थानां तत्त्वज्ञानात्, तत्त्वज्ञानं कस्य तत्त्वज्ञानम् इत्युक्ते एतेषां पदार्थानां तत्त्वज्ञानं, तत्त्वज्ञानात् निःश्रेयस अधिगमः, निःश्रेयस प्राप्तिः। निःश्रेयसः इत्युक्ते श्रेयः भवति, ऐश्वर्यं भवति, सम्पत्तिर्भवति, प्राप्तिर्भवति। तस्य नितान्तश्रेयस्त्वं, ततः परं श्रेयः नास्ति इत्यर्थः। अतः परमश्रेयः, परमश्रेयः इति मोक्षः एव तस्य अधिगमः। निःश्रेयस अधिगमः, अधिगमः प्राप्तिः, ज्ञानेन प्राप्तिः इत्यनेन अधिगमः इत्युक्तः तत्त्वज्ञानात् भवति इति। एतदेव तत्त्वज्ञानं नैयायिकमते ज्ञानत्वेन उच्यते। तत्त्वज्ञानमित्युक्ते तत्त्वानाम्, एतेषां तत्त्वानां ज्ञानं, पृथक् पृथक् स्वरूप निर्णयः, साधर्म्य वैधर्म्य भावेन निर्णयः। स्वरूपं ज्ञात्वा, एकैकस्य स्वरूपं ज्ञात्वा, भेदाञ्च ज्ञात्वा अनन्तरं परस्पर साधर्म्य वैधर्म्य निर्णयः तत्त्वज्ञानमुच्यते यतैः। अस्माभिः वेदान्तेऽपि तथैव, किन्तु वेदान्ते स्वरूपज्ञानमित्युक्ते आत्मानुभवः, ब्रह्मानुभवः इत्येव, किन्तु अत्र साधर्म्य वैधर्म्याभ्यां स्वरूपज्ञानं भवति। निरूपणानन्तरं, वस्तुनः स्वरूप निरूपणानन्तरम् अन्यस्माद् वस्तुनः अस्य साधर्म्यं वैधर्म्यं च ज्ञातव्यमिति। तथैव पदार्थ उद्देश्य सूत्रमेव ततः परम् एकैकस्य विचारः अग्रे प्रवर्तिष्यते। अतः अग्रे एव चिन्तयामः। अनन्तरं द्वितीयसूत्रं प्रयोजनसूत्रम् अथवा प्रयोजनक्रमसूत्रम् इति अस्ति। पदार्थ उद्देश्य सूत्रम् इति अत्र लिखितं, तद् अनुवर्तते इति। अस्य अधिगमात्, तत्त्वज्ञानात् निःश्रेयस अधिगमः इत्युक्तं, किन्तु स निःश्रेयस अधिगमः केन क्रमेण भवति? साक्षात् साधनं किं, क्रमेण साधनं किं? सर्वं च किमपि वयं प्राप्स्यामः, तद् प्राप्त्यर्थं साधनानि आवश्यकानि, अथवा साधनम् आवश्यकम्, एकं वा द्वौ वा किमपि। साधनप्राप्तिः क्रमेण भवति। साक्षात् साधनमिति एकं भवति, क्रमसाधनमिति अपरं भवति। यथा मोक्षस्य साक्षात् साधनं ज्ञानमेव, ज्ञानादेव तु कैवल्यम्। यदेवि तथैव इच्छन्ति, तत्त्वज्ञानात् कैवल्यमिति। तद् साक्षात् साधनमित्युच्यते। साधनम् असाधारणं करणं भवति, असाधारणं करणं यद्भवति तदेव साधनं, साधकतमं यद्भवति। साधकतममिति अन्तिमं साधनं, ततः परं श्रेयः इति, ततः परं प्रयोजनं
लभ्यते, साक्षात् लभ्यते। किन्तु तद् साधन सिद्ध्यर्थं यानि अपराणि साधनानि आवश्यकानि तानि क्रमेण योज्यन्ते इति। तत्रैव ज्ञानाद् पूर्वं कर्माणि यावन्ति अपेक्षितानि तथा उपासनानि अपि अपेक्षितानि, क्रमेण तत् सर्वं साधनीयानि इति। एवं कर्म उपासना अथवा अभ्यासः समाधि साधनानि तत्सर्वं समाप्य अन्ते यथा ज्ञानमुत्पद्यते, ज्ञान उत्पत्ति अनंतर क्षणे एव, ज्ञान उत्पत्ति अनंतर क्षणे एव तत्फलप्राप्तिः। एवं सकृद्विभादमिति भवति, तत्रैव मोक्षः लभ्यते इति। यथा वयं भोजनं भुञ्जामः, बुभुक्षा अस्ति, ततः भोजनस्य आवश्यकता भवति, किन्तु भोजनचर्वण ग्रहण अनन्तरं तृप्तिर्जायते। तदा भोजनांशः उदरं गच्छति, तदा तत् अनन्तरं तृप्तिर्जायते इति। भोजनम् अभवत् इति तृप्तिर्भवति, सन्तोषः जायते। किन्तु तद् सिद्ध्यर्थं भोजन तृप्ति प्राप्त्यर्थं पूर्वं बहूनि कार्याणि कर्तव्यानि, क्रमशः कर्तव्यानि भवन्ति। तत् सर्वं क्रमेण समाप्यैव, यथा भोजनस्य संग्रह सामग्रीणां संग्रहः कर्तव्यः, अनन्तरं पाकः कर्तव्यः, एतत् सर्वं पूर्वम् आवश्यकं, तद् कृत्वा अनन्तरं भवति इति। अयं क्रमः इत्युच्यते। अतः साक्षात् साधनं क्रमेण साधनम् इति, साधनं द्विधा वक्तुं शक्यते। अतः अत्र तद्विषये द्वितीयं सूत्रमस्ति। दुःखजन्म प्रवृत्तिदोषमिथ्याज्ञानानामुत्तरोत्तरापाये तदनन्तरापायादपवर्गः। दुःख जन्म प्रवृत्ति दोष मिथ्याज्ञानानाम् उत्तरोत्तरापाये तद अनन्तरापायात् अपवर्गः। दुःखस्य कारणं भवति जन्म। प्रातःकाले यद् दुःखविषये चिन्तितमस्माभिः, तस्य दुःखस्य, साक्षात् दुःखस्य कारणं किम्? जन्म इव कारणं। जन्म इत्युक्ते इदं शरीरम्, अस्मिन् शरीरे भवामः, अतः एव दुःखम् अनुभवामः। अतः साक्षात् दुःखस्य कारणं भवति जन्म इव। इदं जन्म, तद्दुःखस्य कारणं जन्म। अस्तु, जन्मनः कारणं किम्? जन्मनः कारणं भवति प्रवृत्ति। प्रवृत्तिरेव जन्मनः कारणं भवति। प्रवृत्तिरित्युक्ते हिताहित विषय अनुकूल चेष्टा प्रवृत्तिरित्युच्यते। हित अहित विषय प्राप्ति परिहार अनुकूल चेष्टा इत्युक्ते हितं वा अहितं वा पूर्वं जानीमः। हितं किमस्ति, अहितं किमस्ति, मम किं रोचते, मह्यं किं रोचते, मह्यं किं न रोचते इति पूर्वं जानीमः। तदनुसारेण रागद्वेषौ भवतः। अनुकूलविषये रागः, प्रतिकूलविषये द्वेषः इति क्रमः। अतः हिताहित प्राप्ति परिहार, हितस्य प्राप्त्यर्थं अहितस्य परिहारार्थं, तथा
यत्नं कुर्मः हितस्य प्राप्त्यर्थं यत्नं कुर्मः अहितस्य परिहाराय यत्नं कुर्मः हिताहित प्राप्ति परिहार अनुकूल चेष्टा अनुकूल व्यवहार अनुकूल प्रवृत्ति एवं रागद्वेषौ तत्र भवतः अतः एव उक्तं प्रवृत्ति प्रवृत्ति अनन्तरं प्रवृत्तेः कारणं किं दोषः दोषः इत्युक्ते रागद्वेषौ रागश्च द्वेषश्च भवति यदि रागः भवति तथा तद् वस्तु प्राप्तुं प्रयतामः यदि द्वेषः भवति तद् निवारणार्थं प्रयत्नं कुर्मः एवमेव अस्ति प्रवृत्ति दोष दोषानन्तरं मिथ्याज्ञानं दोषस्य कारणं किम् इत्युक्ते मिथ्याज्ञानं भवति अयथार्थज्ञानम् अप्रमा इत्युच्यते मिथ्याज्ञानेन विपरीतज्ञानेन रागद्वेषौ भवतः ततः ताभ्यां प्रवृत्तिः प्रवृत्तेश्च जन्म प्रवृत्तेश्च इत्युक्ते प्रवृत्तेः कारणात् कर्म भवति धर्माधर्मो ततः जन्म जन्मनः दुःखं जन्मनि एव दुःखम् अनुभवामः इति अतः किं कर्तव्यम् उत्तरोत्तर अपाये येषां पूर्वपूर्वाणां कारणानाम् अपाये निवारणे निवारिते नष्टे तद अनन्तर अपायात् कारणस्य नाशे कार्यस्य नाशं भवति इति सामान्य नियमः एवं मिथ्याज्ञानस्य नाशे दोषनाशः ततः प्रवृत्तिनाशः ततः जन्मनाशः ततः दुःखनाशः अयं क्रमः तदनन्तर अपायात् तदनन्तराणां यथाक्रमम् अपायात् अन्ते अपवर्गः वर्गेभ्यः दुःखेभ्यः मुक्तिरिति अपवर्गः अपवर्गः इति वर्गः इत्युक्ते अत्र दोषः दुःखम् इत्यादि इत्यादि अर्थः ततः अपवर्गः इत्युक्ते दुःखनिवारणम् इति अर्थः मोक्षः इति सामान्यर्थः अपवर्गः मोक्षः भवति निःश्रेयस अधिगमः एवं भवति अनेन क्रमेण भवति इति अयं क्रमः सर्वत्र वर्तते न केवलम् अत्र अपि तु अन्येषामपि दार्शनिकानाम् अयं क्रमः इष्टः एव अतः मिथ्याज्ञान ज्ञानाद् मुक्तिः इति ये वदन्ति तेषां सिद्धान्ते तु एवमस्ति अयं क्रमः अस्य सूत्रस्य तत्र तत्र शास्त्रेषु भगवत्पादाचार्याः अपि इदं सूत्रम् उद्धरन्ति अनेकत्र उद्धृतवन्तः दुःखजन्म प्रवृत्ति दोष मिथ्याज्ञानानाम् उत्तरोत्तराभाये तदनन्तराभायात् अपवर्गः इति अस्तु एतावत्पर्यन्तम् उद्देशसूत्रं प्रतिज्ञासूत्रं विषयनिर्देशः प्रयोजनं च उक्तम् अनेन अधिकारिणः अपि उक्ताः एव भवन्ति अत्र ये अपवर्गं प्राप्तुमिच्छन्ति अथवा निःश्रेयस अधिगममिच्छन्ति ते एव अत्र अधिकारिणः भवन्ति निःश्रेयसं प्राप्तुमिच्छन्ति इति कारणतः तस्य प्राप्त्यर्थं ये प्रयतिष्यमानाः सन्ति ते एव अधिकारिणः अत्र अपवर्गप्राप्तिमिच्छन्ति ते अधिकारिणः तेषां किं कार्यमित्युक्ते तत्त्वज्ञानं प्राप्तव्यं तस्य अधिगमाय किं कर्तव्यं तत्त्वज्ञानं प्राप्तव्यं तत्त्वज्ञानादेव निःश्रेयस प्राप्नुवन्ति इत्यतः तत्त्वज्ञानम् आवश्यकम् तत्त्वज्ञानार्थं येषां पदार्थानां विवेकः आवश्यकः प्रमाणादि पदार्थानां विवेकः आवश्यकः अतः एव इत आरभ्य प्रमाण प्रमेयादीनां विचारः प्रवर्तते इत्यर्थः तृतीय सूत्रे प्रमाण उद्देश्य सूत्रम् प्रत्यक्षानुमान उपमान शब्दाः प्रमाणानि
प्रमेय सिद्ध्यर्थम यद करणम उपयुज्यते प्रमाकरणम तदेव प्रमाणमिति उच्यते। प्रमाणमित्यस्य को अर्थः प्रमाकरणं प्रमाणम्। प्रमेय ज्ञानम् आवश्यकं, तदर्थं प्रमाणमपि आवश्यकम्। अतः प्रमेय सिद्ध्यर्थं प्रमाण प्रयोगः। तत्र प्रमाणानि भवन्ति प्रत्यक्ष अनुमान उपमान शब्दाः प्रमाणानि। एतानि प्रमाणानि। अत्र प्रमाणतो अर्थप्रतिपत्तौ प्रवृत्ति सामर्थ्याद् अर्थवद् प्रमाणमिति भाष्ये अस्ति। वयं तो केवलं सूत्राणाम् अर्थमेव सामान्यतः पश्यामः, किन्तु यत्र यत्र विशेष अर्थः भाष्ये उक्तः तमपि तत्र तत्र उद्धृत्य पश्यामः। अत्र प्रमाणानां प्रयोजनं किम् इत्युक्ते एतानि प्रमाणानि आवश्यकानि वा न वा इति विवक्षायां केचन वदन्ति अन्यस्मादपि कारणाद् प्रमेय सिद्धिर्भवति। मोक्ष सिद्धि केवलं प्रमाणैरेव भवति इति न, अन्यस्मादपि कारणाद् भवन्ति। यदा भक्ताः भक्तिवादिनः ते तु वदन्ति एतत् सर्वं प्रत्यक्षानुमान उपमान शब्द एतत् सर्वं ज्ञात्वा तर्कादिकं ज्ञात्वा किं कुर्मः, केवलं भगवद् आराधनं कुर्मः, भगवद् आराधनेनैव एतेषां सर्वेषां सिद्धिर्भवति इति वदन्ति केचन। तान् प्रति एवं वक्तव्यम् इति उद्देश्येन भाष्ये उक्तं प्रमाणतः अर्थप्रतिपत्तौ प्रमाणाद्धि प्रमेयसिद्धिः इति नियमः। प्रमेयं साधितुं ज्ञातुं यदि इच्छन्ति तदर्थं प्रमाण अपेक्षैव। तद् प्रमाणप्राप्तिः भक्त्या भवति वा कर्मणा भवति वा अन्यस्माद् उपायात् भवति वा इति अन्यः विषयः, किन्तु प्रमाणादेव प्रमेयसिद्धिः इत्यत्र संशयः नास्ति। यदा मया उक्तं पूर्वमेव क्रमोपायत्वेन उपायान्तराणि अपि सन्ति, तेषां निराकरणं न कुर्मः, किन्तु साक्षात् उपायः सन इति वदामः। साक्षात् तु तत्त्वज्ञानादेव भवति, प्रमाणादेव प्रमेयसिद्धिः। प्रमाणज्ञानं कथं भवति, झटिति कथं साधयितुं शक्नुमः इति विषये यदि उपायान्तराणि सन्ति चेत् स्वीकुर्मः, यदि झटिति तत् प्राप्यते चेत्। अन्यथा प्रमेयसिद्धिस्तु प्रमाणादेव भवति इत्यर्थम् अर्थप्राप्तौ प्रवृत्तिसामर्थ्यसम्बन्धः। प्रवृत्तिसामर्थ्यसम्बन्धः इत्युक्ते यद् प्राप्तुमिच्छति, यद् ज्ञानं प्राप्तुमिच्छति तदर्थं या प्रवृत्तिरावश्यकी तादृशी प्रवृत्ति वक्तव्या। यथा उत्तरदेशं प्रति गन्तुकामः कदापि पश्चिमदेशं प्रति गमनाय तस्मिन् याने न उपविशति। यानं यदि पश्चिमदेशं प्रति गच्छति तस्य उत्तरदेशप्राप्तिर्न भवति। एवमेव यत्र गन्तव्यं तदनुसारेणैव कार्यं कर्तव्यम्। अन्यत् कृत्वा अन्यत् प्राप्तिः कुतोपि कथमपि न भवति। अतः अत्रापि भाष्यकाराणाम् अभिप्रायः अर्थवद् प्रमाणं, प्रवृत्तिसामर्थ्याद् अर्थवद् प्रमाणं। प्रत्येकं प्रमाणस्य प्रयोजनमेवं वर्तते, तत्तदर्थप्राप्तिरेव इति। प्रत्यक्ष अनुमानादीनां लक्षणम् अग्रे चतुर्थसूत्रे प्रत्यक्षस्य लक्षणं
इन्द्रियार्थसन्निकर्षोत्पन्नं ज्ञानम् अव्यवतेष्यम् अव्यभिचारी व्यवसायात्मकं प्रत्यक्षम् प्रत्यक्षस्य इदं लक्षणम्। प्रत्यक्ष शब्दस्य अर्थः प्रदिगतम् अक्षं प्रत्यक्षमिति। अत्र प्रादिसमासः प्रदिगतम् अक्षम्। अक्षमित्युक्ते इन्द्रियमित्यर्थः। इन्द्रियं प्रति गतं प्राप्तमिति प्रत्यक्षम्। अत्र प्रादिसमासे अभिधेय लिङ्गनियमः अस्ति। उत्तरपद लिङ्गमिति नास्ति, अभिधेयलिङ्गम्। अभिधेय अनुसारेण लिङ्गपरिवर्तनं भवति अत्र प्रत्यक्षशब्दस्य। यथा प्रत्यक्षः अर्थः, प्रत्यक्षो अर्थः, प्रत्यक्षा बुद्धिः। बुद्धिशब्दः स्त्रीलिङ्गः चेत् प्रत्यक्षा बुद्धिः इत्यादि लिङ्गपरिवर्तनं भवति। प्रत्यक्षम् अत्र ज्ञानम्, अतः इति प्रत्यक्षं ज्ञानम्। ज्ञानं नपुंसकलिङ्गम् इत्यतः प्रत्यक्षं ज्ञानम्। प्रत्यक्षो अर्थः, प्रत्यक्षा बुद्धिः इति अभिधेय अनुसारेण लिङ्गनिर्णयः। अस्तु, प्रदिगतम् अक्षम् इत्युक्ते प्रत्यक्षम् इत्युक्ते इन्द्रियाणां सन्निकर्षः आवश्यकः इति ज्ञापितं भवति। अत्र इन्द्रियार्थ सन्निकर्ष उत्पन्नम् इति प्रथममेव उक्तम्। इन्द्रियार्थ सन्निकर्षः, इन्द्रियार्थ सन्निकर्षः इति पूर्वं भवद्भिः ज्ञातमिति मन्ये। षड्विधः सन्निकर्षः भवति। तर्कसङ्ग्रहे तदुक्तमस्ति प्रत्यक्षखण्डे। षड्विधः सन्निकर्षः, तदेव इन्द्रियार्थ सन्निकर्षः इत्युक्ते। तस्माद् इन्द्रियार्थ सन्निकर्षात् यदि ज्ञानं भवति, अत्र संयोगः इति प्रथमः सन्निकर्षः, संयोगसन्निकर्षः इत्यस्ति। संयोगसन्निकर्षः केषां भवति? चक्षु त्वक् मनोभिः द्रव्यप्रत्यक्षे, द्रव्यप्रत्यक्षजनने संयोगः सन्निकर्षः। संयोगसन्निकर्षः चक्षुषा त्वचा मनसा च प्रत्यक्षजनने। कस्य प्रत्यक्षजनने? द्रव्यमात्रप्रत्यक्षजनने। द्रव्यप्रत्यक्षजनने संयोगः सन्निकर्षः। ततः द्रव्यप्रत्यक्षज्ञाने जाते तदा किं भवति? संयुक्तसमवायः एवं भवति। द्वितीयः संयुक्तसमवायः। संयुक्त इत्युक्ते संयोगः जातः यत्र वर्तते, संयुक्तेन संयुक्तः, संयोगेन संयुक्तः। द्रव्यं द्रव्यसंयोगः जातः, अतः इदानीं द्रव्यं किमस्ति? संयुक्तमस्ति। केन संयुक्तं? चक्षुषा संयुक्तं, त्वचा वा संयुक्तं, मनसा वा संयुक्तमस्ति। तत्र संयुक्तसमवायः भवति। संयुक्तसमवायेन किं जायते? तत्र द्रव्ये समवेदमिदस्ति। द्रव्ये समवायसम्बन्धेन यः तिष्ठति। द्रव्ये समवायसम्बन्धेन किं किं तिष्ठति? एवम् अत्र प्रश्नाः भवन्ति। भवन्तः तर्कसङ्ग्रहं ज्ञात्वा इदानीं पठन्ति इति मत्वा पृच्छामि। संयुक्तसमवायः। द्रव्ये गुणः
केन सम्बन्धेन तिष्ठति? समवायसम्बन्धेन। क्रिया केन सम्बन्धेन? द्रव्ये क्रियायाः सम्बन्धः समवायसम्बन्धः। एवं जातिः सामान्यं समवायसम्बन्धे। अतः किं वक्तुं शक्यते? द्रव्ये यः गुणः, द्रव्यगतगुणः, द्रव्यगतजातिः, द्रव्यगतक्रिया च केन सन्निकर्षेण ज्ञायते? संयुक्तसमवायसन्निकर्षेण ज्ञायते इत्यर्थः। इदानीं पटे अस्मिन् पटज्ञानं पूर्वं जातं, तत्तु संयोगेन, संयोगसन्निकर्षेण पटज्ञानं जातम्। अनन्तरक्षणे पटे यः गुणः, इदानीं पटे रूपगुणमस्ति, रूपगुणः वर्तते, तत् केन ज्ञायते? संयुक्तेन, चक्षुषा संयुक्तेन पटेन सह वर्तमानः, तस्मिन् समवायसम्बन्धेन वर्तमानः गुणः। अतः तस्य रूपज्ञानं संयुक्तसमवायेन भवति इति अर्थः। तदेव अस्मिन् पटे द्रव्यगत पटगत जातिरपि अस्ति। पटत्वं, वस्त्रत्वम् इति जातिरस्ति। सा च जातिः संयुक्तसमवायेन ज्ञायते। कुतः? संयुक्ते पटे जातिः समवायसम्बन्धेन वर्तते इति, संयुक्तसमवायेन ज्ञायते। एवं क्रिया, पटे अस्मिन् यदि क्रिया भवति चेत् सापि क्रिया चलनादिकं क्रिया अस्ति, सा च क्रिया संयुक्तसमवायेन ज्ञायते इत्यर्थः। अतः अत्र घ्राण रसन चक्षुस्त्वं मनोभिः इति योजनीयम्। घ्राण रसन त्वक् मनोभिः, त्वं मनोभिः द्रव्यसमवेतानां गुण जाति क्रियाणां प्रत्यक्ष ज्ञानं संयुक्त समवाय सन्निकर्षेण भवति। द्वितीयमस्ति संयोगः संयुक्तसमवायः। अनन्तरं संयुक्तसमवेदसमवायः इत्युक्ते संयुक्ते पटे समवायसम्बन्धेन यद्वर्तते तस्मिन्नपि समवायसम्बन्धेन यद्वर्तते। संयुक्त समवेत समवायसम्बन्धेन, समवायसम्बन्धेन यद्वर्तते तस्य नाम समवेतमिति। समवेतम् इत्युक्ते को अर्थः? समवायसम्बन्धेन वर्तते इत्यर्थः। अतः संयुक्त समवेद समवायः तृतीयसन्निकर्षः। तेन किं किं ज्ञायते? तेन तैरेव घ्राण रसन चक्षुस्त्वग् मनोभिः पूर्वोक्तस्य अनुवर्तनं। घ्राण रसन चक्षुस्त्वं मनोभिः गुणगत सामान्य आदि प्रत्यक्षजने। गुणस्य इदानीं रूपगुणं तु रूपगुणज्ञानम् अभवत् पूर्वं। तस्मिन् गुणे यः सामान्यधर्मः अस्ति गुणत्वं, तद् ज्ञानं। द्रव्ये सामान्यं, पटे पटत्वं, तत्र गुणः वर्तते रूपं, रूपे च रूपत्वमिति। रूपत्वज्ञानं समवायसम्बन्धेन वर्तते। समवेते रूपे समवायसम्बन्धेन रूपत्वं वर्तते। अतः रूपत्वादि ज्ञाने तैरेव घ्राण रसन चक्षुस्त्वं मनोभिरेव भवति। यस्य ज्ञानं येन भवति तत् सामान्यस्य ज्ञानमपि तेनैव इन्द्रियेण भवति इति नियमः। अतः गुणगत सामान्य प्रत्यक्ष जनने संयुक्त समवेद समवायः संबंधः। एतत् सर्वं चक्षुरादि इन्द्रिय विषये उक्तम्। अनन्तरं समवायः सन्निकर्षः। समवाय सन्निकर्षः श्रोत्रेण शब्द प्रत्यक्ष जनने। केवलं श्रोत्रेन्द्रियेण
शब्दज्ञाने समवायसम्बन्धः कुतः श्रोत्रेण शब्दज्ञानं श्रोत्रे कर्णशष्कुल्य अन्तर्वर्ति आकाशे श्रोत्रमित्युक्ते किमस्ति कर्णशष्कुली अन्तर्वर्ति आकाशः एव श्रोत्रमित्युच्यते तस्मिन् आकाशे शब्दः गुणः समवायसम्बन्धेन वर्तते अतः एव केवलं समवायसम्बन्धः इत्येव अस्ति तत्र संयोगादिकं न भवति कुतः इत्युक्ते साक्षादेव श्रोत्र इन्द्रियस्य स्वरूपमेव शष्कुल्य अन्तर्वर्ति आकाशः इति ततः तत्र आवश्यकता नास्ति तो शब्द प्रत्यक्ष जनने समवायः सम्बन्धः अनन्तरं शब्दगत सामान्य ज्ञाने शब्दे यद् समवायसम्बन्धेन वर्तते शब्दे समवायसम्बन्धेन किं वर्तते शब्दत्व जातिः शब्दे समवायसम्बन्धेन शब्दत्व जातिरेकमेव अस्ति अतः समवेद समवायः इत्युच्यते पंचमः समवेद समवायः शब्द सामान्य ज्ञान जनने शब्द सामान्य प्रत्यक्ष जनने समवेद समवायः सम्बन्धः तदपरं भावपदार्थानां चिन्ता अभवत् अनन्तरं विशेष विशेषण भावः सन्निकर्षः विशेषण विशेष्य भाव विशेष विशेषण भावः सन्निकर्षः अयं सन्निकर्षः अभाव ज्ञान जनने भवति अभावस्य ज्ञानकरणे कुत्रापि अभावं जिज्ञासामः चेत् तद् ज्ञानकरणे विशेष्य विशेषण भावः सन्निकर्षः तत्र मन सहित पंचेन्द्रिये सह भवति यथा रूप अभाव ज्ञानं केन भवति चक्षुषा भवति चक्षुषा एव रूप अभाव ज्ञानं ज्ञातुं शक्नुमः अत्र नियमः एवं वर्तते येन इन्द्रियेण यः विषयः ज्ञायते चक्षुषा रूप विषयः ज्ञायते येन इन्द्रियेण यः विषयः ज्ञायते तस्य सामान्यम् इत्युक्ते रूपत्वं तस्य अभावः रूपस्य अभावः त्रयमपि तेनैव इन्द्रियेण ज्ञायते इति नियमः रूप अभाव ज्ञानं चक्षुषा एव ज्ञातुं शक्यते न अन्येन इन्द्रियेण अन्येन इन्द्रियेण नैव ज्ञातुं शक्यते इत्यर्थः अतः अत्र घटः वर्तते न वर्तते इति निश्चयः चक्षुषा एव भवितुमर्हति अन्येन इन्द्रियेण न कर्तुं शक्यते इति किन्तु स्पर्शेण अपि कर्तुं शक्यते यत् चक्षुषा ज्ञायते तद् स्पर्शेन्द्रियेण अपि भवति तत्र घटस्य स्पर्शं यदि जानीमः चेत् तत्र तेन अपि ज्ञातुं शक्यते किन्तु अयं नियमः येन इन्द्रियेण यद् ज्ञायते तस्य सामान्यं तथैव तस्य अभावोऽपि तेनैव इन्द्रियेण ज्ञायते यद् गृहीतं वा मया यदुक्तम् अयं नियमः इति नियमेन एवमेव भवति इत्यर्थः एवं विशेषण विशेष भावेन मनसहित पंचेन्द्रियैः अभावज्ञानं भवति इति प्रत्यक्षस्य एवं नियमः इंद्रियार्थ सन्निकर्ष उत्पन्नम् इति एतावत् इंद्रिय भवति चक्षुरादीनि इन्द्रियाणि तेषां नियत अर्थाः सन्ति नियत इंद्रियस्य नियत अर्थेन सह सन्निकर्षः संयोगः संयुक्त समवायः इत्यादि क्रमेण जायते तेन तस्माद् उत्पन्नं ज्ञानं तदेव इंद्रियार्थ सन्निकर्ष उत्पन्नं ज्ञानम् अव्यपदेश्यं भवति अव्यभिचारी भवति व्यवसायात्मकं च भवति इति त्रिधयं विशेषणमस्ति तद्विषये चिन्तयामः अव्यपदेशमित्युक्ते अत्र प्रत्यक्षं द्विधा भवति सविकल्पकं
निर्विकल्पकं च इति। सविकल्पक प्रत्यक्षं निर्विकल्पकम् एतत् सर्वं पूर्वं तर्कसङ्ग्रहे एव ज्ञातम्। सविकल्पकं यद् भवति तद् व्यवसायात्मकम् इत्युच्यते। तस्यैव नाम व्यवसायात्मकमिति। सर्वं तत्र स्पष्टं ज्ञायते इत्यर्थः। व्यवसायात्मकमिति निश्चयात्मकम् इत्यर्थः। व्यवसाय शब्दस्य अर्थः अत्र निश्चयः इति। लोके तु व्यवसायः इत्युक्ते व्यापारादिकं भवति, बिसिनेस् इति भवति, किन्तु अत्र निश्चयः व्यवसायात्मिका बुद्धिः इति गीतायामपि अस्ति। तो व्यवसायात्मकं सविकल्पकं ज्ञानं भवति निश्चयात्मकं। तत्र चक्षुषा ज्ञायते चेत् चक्षुषा यद् ज्ञायते तस्य स्पष्टज्ञानं तथैव स्मरामः, संशयोऽपि न जायते इत्यर्थः। यद् व्यवसायात्मकं सविकल्पकं। तत्र निर्विकल्पकं यद् भवति अव्यपदेश्यं भवति। निर्विकल्पकज्ञानम् अव्यपदेश्यं भवति। निर्विकल्पकज्ञानस्य लक्षणं किमुक्तं तर्कसङ्ग्रहे? निष्प्रकारकं ज्ञानम् इदं किञ्चिदिति। सप्रकारकज्ञानं सविकल्पकं। सविकल्पकं सप्रकारकम् इति पर्यायवाचकः। प्रकारेण सह वर्तते सप्रकारम्। प्रकारम् इत्युक्ते घटत्वविशिष्ट घटाकारकं ज्ञानं। घटज्ञानं घटत्वविशिष्टं भवति चेत् सप्रकारकम् इत्युच्यते। तद् स्पष्टं ज्ञानं भवति, किन्तु निष्प्रकारकं भवति। तत्र प्रकारकज्ञानं नास्ति। इदं किञ्चिदित्येव सामान्यज्ञानं भवति। तस्यैव नाम निष्प्रकारकज्ञानं निर्विकल्पकमिति। इदं किञ्चित् तद् किमिति व्यपदेष्टुं न शक्नुमः। यदि सम्यक् रूपं ज्ञायते चेत् व्यपदेष्टुं शक्नुमः, रूपं न ज्ञायते चेत् व्यपदेशः न भवति। अतः एव निष्प्रकारकज्ञानं निर्विकल्पकज्ञानम् अव्यपदेश्यम् इत्युच्यते। व्यपदेष्टुं न शक्नुमः इत्यर्थः। किञ्चित् ज्ञातं, किं ज्ञातं, कथं ज्ञातं, किमस्ति इति न ज्ञातुं शक्यते। अतः पूर्वं यद् अधीतं बहुकालात् परं यदि कश्चित् पृच्छति न्यायशास्त्रम् अधीतं वा भवद्भिः? आम् अधीतमस्माभिः एतावत् वक्तुं शक्यते। किम् अधीतं? सूत्राणि कानि? तत्र स्पष्टं ज्ञानं न भवति, अव्यपदेश्यं भवति। एवं व्याकरणम् अधीतम् इत्युक्ते काले वर्षेभ्यः पूर्वं व्याकरणम् अधीतमस्ति, किन्तु सूत्राणि वदन्तु इत्युक्ते कर्तुं न शक्यते। वैयाकरणखसूजिरिति भवति। खसूजिः, खसूजि इत्युक्ते खम् आकाशं सूजयति इत्यर्थः। व्याकरण सूत्रे पृष्ठे तत्र यण सूत्रं किं भवति इति पृष्ठे अद्यत्वे आकाशे मेघाः बहु दृश्यन्ते, वर्षाः खलु भदन्ति इति मन्ये इति विषयान्तरं गत्वा सूजयति इति। खं सूजयति आकाशं सूजयति इत्यर्थः। तद् विषयान्तरं गच्छति, तदा वक्तुं न शक्यते इति। तथापि अव्यपदेश्यं भवति, किन्तु अत्र तादृशम् अव्यपदेशं न। अत्र तु निष्प्रकारकत्वात् अव्यपदेश्यं निर्विकल्पकज्ञानम् एवं भवति इत्यर्थः। व्यपदेश्यं भवति यत्र विशेषणं नाम जात्यादि विशेषेण सह वर्तते चेत् तद् व्यपदेश्यम् इत्युच्यते। विशेषण विशिष्ट नाम जात्यादि स्पष्टं ज्ञानं यत्र भवति। अयं पटः इति ज्ञाते, प्रत्यक्षतः ज्ञाते, पटस्य जातिः, पटस्य विशेषणं, विशेषणमिति गुणादिकमपि भवति, जात्यादिकमपि, नाम जात्यादिकं सर्वं विशेषणत्वेन युज्यते। तद् सर्वं मिलित्वा येन प्रकारेण ज्ञानं भवति तद् ज्ञानं व्यपदेश्य ज्ञानम् इत्युच्यते, स्पष्ट ज्ञानम् इत्युच्यते। विशेषण विशेष भावेन सविकल्पकं भवति, अतएव सप्रकारकं ज्ञानम् इत्युक्तम्। तद् रहितं चेत्, नाम जात्यादि विशेषण रहितं चेत् अस्पष्टम् अव्यपदेश्यम् इत्युच्यते।
एवमेव सविकल्पक निर्विकल्पस्य भेदः एवं अत्र अव्यपदेश्यम् किन्तु अव्यभिचारी भवति कदाचित् न व्यभिचरति इत्यर्थः येन रूपेण ज्ञातं येन स्वरूपेण ज्ञातं यद् ज्ञानं यथा ज्ञातं तथैव तद् ज्ञानं तिष्ठति कालान्तरेऽपि यत् ज्ञानं यथा ज्ञातं तथा कालान्तरे न तिष्ठति चेत् तत् ज्ञानं किं व्यभिचारी इत्युच्यते अन्यथा भवति इत्यर्थः सर्परूपेण ज्ञातं ज्ञानं कालान्तरे रज्जुरूपेण परिवर्तते चेत् परिवर्तिष्यते चेत् तद् ज्ञानम् अव्यभिचारी न अपि तु व्यभिचारी भवति अतः ज्ञातव्यं स्पष्टज्ञानं व्यभिचारी न मा भूदिति अव्यभिचारी व्यवसायात्मकं तदेव उच्यते व्यवसायात्मकं निश्चयात्मकमिति तत्र जात्यादि नाम जात्यादीनां निश्चयः जातः इदमेव प्रत्यक्षज्ञानम् पूर्व अत्र सूत्रे पूर्वांशः इन्द्रियार्थसन्निकर्षोत्पन्नं ज्ञानमिति पूर्वांशः उत्पत्तिप्रकारः अनन्तरम् उत्तरांशः विशेषणत्रयं यद्वर्तते तद् ज्ञानस्य स्वरूपम् अतः एतत् स्पष्टं ज्ञानं सिद्धमस्ति इत्यर्थः अत्र नैयायिकानाम् अयं क्रमः वर्तते ज्ञानप्राप्तिक्रमः इत्युक्ते साक्षात् अस्माभिः चक्षुषा ज्ञानं भवति इति साक्षात् भवति इति अनुभवः किन्तु नैयायिकपद्धत्या तु तेषां परिपाटी अन्या वर्तते प्रथमं ज्ञानात् पूर्वम् आत्ममनस्संयोगः जायते कुतः इत्युक्ते सर्वं ज्ञानम् आत्मनि समवायसम्बन्धेन जायते उत्पद्यते इति तेषां सिद्धान्तः तच्च मनस्संयोगेनैव भवति आत्मा स्वरूपतः ज्ञानरहितः आत्मनि स्वरूपज्ञानमिति नास्ति स्वरूपतः जडात्मा वर्तते आत्मा जडरूपः जडः वर्तते तत्र मनस्संयोगः यदा जायते नामजात्यादिसहितं मनस्संयोगः चक्षुरादिसहितं यज्जायते तत्र तथैव ज्ञानम् उत्पद्यते अतः ज्ञानार्थम् आत्ममनस्संयोगः आवश्यकः कुतः इत्युक्ते सुषुप्तौ अपि भवामः सुषुप्तौ अपि विषयाः सन्ति अस्माकं परितः विषयाः सन्ति किन्तु सुषुप्तौ किमपि न ज्ञायते ज्ञानं न भवति जडरूपेण सुषुप्तिम् अनुभवामः गाढनिद्राम् अनुभवामः तत्र आत्मा जडरूपेण तिष्ठति ज्ञानहीनः इति अनन्तरं जाग्रत्काले उत्थानावस्थायां मनस्संयोगः यदा जायते तथैव तस्मिन् क्षणे ज्ञानम् उत्पद्यते इत्यतः प्रथमम् आत्ममनस्संयोगः अस्तु अनन्तरं द्वितीयक्षणे मनसः इन्द्रियाणां च संयोगः अथवा इन्द्रियस्य संयोगः आत्ममनस्संयोगानन्तरं तस्य मनसः यस्य मनसः आत्मना संयोगः जातः तस्य मनसः इन्द्रियेण सह संयोगः द्वितीयक्षणे भवति अतः मन इन्द्रियसंयोगः तदनन्तरं मनसंयुक्त इन्द्रिय अर्थसन्निकर्षः पूर्ववत् जायते इन्द्रियार्थसन्निकर्षात् पूर्वं एतद् द्वयं भवति मन इन्द्रियसंयोगः आत्म मनस्संयोगः यदि अन्यत्र मनः भवति अन्यत्र मनाभूवं न किञ्चित् अवेदिशम् इति भवति चेत् विषयज्ञानं न भवति विषयः स्पष्टं पुरतः वर्तते किन्तु न ज्ञायते कदाचित् घण्टात् नादमपि न शृणुमः
यदि अन्यत्र मनाः भवति चेत् तदेव अत्रापि तद् वक्तव्यम्। अतः आत्ममनसंयोगः एकाग्रता भवति, मन इन्द्रियसंयोगः अनन्तरम् एकाग्रतया भवति, ततः परम् इन्द्रियार्थ सन्निकर्षः, सन्निकर्षानन्तरं यथा योग्यं विषयज्ञानं भवति इति प्रत्यक्षः। षड्विधः प्रत्यक्षं कतिविधं भवति, षड्विधं भवति इति वक्तव्यम्। एतैः एव सन्निकर्षैः, षड्विधसन्निकर्षैः षड्विधं प्रत्यक्षज्ञानं भवति इति प्रत्यक्षविषये एतावत् ज्ञानमस्ति। अनन्तरं प्रत्यक्ष अनुमान उपमानाः इति अनुमानस्य विचारं कुर्मः पञ्चमसूत्रे। अथ तत्पूर्वकं त्रिविधम् अनुमानं पूर्ववत् शेषवत् सामान्यतो दृष्टं च। अथ इति प्रत्यक्षात् पृथक् कृत्य उच्यते। प्रमाणेषु प्रत्यक्ष अनन्तरम् इत्यर्थः। अथ शब्दस्य प्रयोगेण प्रत्यक्ष अनन्तरमेव अनुमानं भवति। प्रत्यक्षस्य प्रत्यक्ष उपजीवी भवति अनुमानं। यद्यपि अनुमानं प्रमाणान्तरं, तथापि प्रत्यक्ष उपजीवी एव भवति। एवमेव उपमानमपि शाब्दबोधोऽपि प्रत्यक्ष उपजीवी एव भवति। अतः चार्वाकाः प्रत्यक्ष एकमेव प्रमाणमिति वदन्ति। किम् अन्यैः प्रमाणैः प्रत्यक्षं विना अन्यद् किमपि न सिद्ध्यति इत्यर्थः इति प्रत्यक्षमेकमेव प्रमाणमिति। तत्र अथ तत्पूर्वकम् इत्युक्ते प्रत्यक्षपूर्वकं त्रिविधम् अनुमानं, त्रिप्रकारकम् अनुमानं भवति। तस्य नाम पूर्ववत् अनुमानम् इति एकं, शेषवत् इति द्वितीयं, सामान्यतो दृष्टमिति तृतीयम्। एतद् तर्कसङ्ग्रहे किम् अधीतं भवद्भिः? केवलान्वयी लिङ्कं, केवलव्यतिरेकी, अन्वयव्यतिरेकी इति त्रिधा तत्रापि उक्तं, किन्तु अत्र भेदः वर्तते। तद् नव्यन्यायानुसारेण तथा भवति, अत्र प्राचीनन्यायानुसारेण। एतद्विषये तर्कसङ्ग्रहे चर्चा नास्ति। पूर्ववद् शेषवद् सामान्यतो दृष्टम् अस्य चर्चा तत्र न वर्तते। पूर्ववत् इत्युक्ते पूर्वेण कारणेन सह इत्यर्थः। पूर्वशब्दस्य अस्य अत्र अर्थः कारणमिति। कारणेन सह यदनुमानं भवति इत्युक्ते कारणेन कार्यानुमानं, कारणेन लिङ्गेन, कारणेन उपायेन, प्रमाणेन कार्य अनुमानं यत्र जायते तत्र पूर्ववत् अनुमानमित्युच्यते। तत् कथं? दृष्टान्तमेकं पश्यामः। यथा मेघं दृष्ट्वा वृष्टिरनुमीयते। आकाशे घनमेघं दृष्ट्वा, कृष्णमेघं दृष्ट्वा अनन्तरमेव वृष्टिर्भवति इति। कारणं किं भवति? मेघः, वृष्टिः कार्यं। मेघेन वृष्टिज्ञानं यथा कारणेन कार्यज्ञानम्, एतद्भवति पूर्ववत्। शेषवत् इत्युक्ते शेषशब्दस्य अर्थः कार्यमिति। कार्येण सह कारणज्ञानम्, एतत् सामान्येन भवति। कार्यं दृष्ट्वा कारणम् अनुमिनुमः। यथा नद्यां पश्यामः, जलप्रवाहं पश्यामः, किन्तु यत्र स्मः तत्र वृष्टिर्न जाता। जलप्रवाहं तु पश्यामः, वृष्टिरत्र न दृश्यते। तदा किम् अनुमीयते? जलस्रोतसि, नदीस्रोतसि पूर्णनदीं दृष्ट्वा नद्याः स्रोतसि वृष्टिरभवत्, तदेव अत्र जलप्रवाहः इति। कार्यं दृष्ट्वा कारणानुमानं। कार्यं किं भवति? जलप्रवाहः, पूर्णजलप्रवाहः कार्यं भवति।
तद् तेन अनुमीयते रोदसी वृष्टिरभवति इति कार्येण कारणानुमानम् इति सामान्यतः। अनन्तरं सामान्यतो दृष्टम् इति कार्यकारणसम्बन्धं विनैव दृष्टम् इत्यर्थः। पूर्वयोः कार्यकारणसम्बन्धः वर्तते, कारणेन कार्यानुमाने कार्येण कारणानुमाने च कार्यकारणसम्बन्धः दृश्यते, किन्तु अन्येषु स्थानेषु कार्यकारणसम्बन्धं विनैव अनुमानं भवति इति। यथा सूर्योदयं दृष्ट्वा कमलानां पद्मानां विकासः, पद्मानि विकसन्ति, सूर्योदये पद्मानि विकसन्ति, किन्तु सूर्योदयस्य सूर्यप्रकाशस्य पद्मानां च कार्यकारणसम्बन्धः कश्चन न विद्यते एव, कार्यकारणसम्बन्धः नास्ति, किन्तु तथा दृश्यते। कश्चन सम्बन्धः अस्ति वा न वा इति अन्वेषणीयं, साक्षात् कार्यकारणसम्बन्धः तत्र न वर्तते, किन्तु कमलानां विकासः सूर्योदये भवति इति दृष्टम्। एवमेव एकत्र आम्रतरौ आम्रवृक्षे पुष्पाणि दृष्ट्वा देशे अस्मिन् यत्र यत्र आम्रवृक्षाः सन्ति तत्र सर्वत्र पुष्पाणि अपि भवेयुः इति ज्ञास्यामः। तद् ज्ञानं स्पष्टं भवति, सम्यक् ज्ञानं भवति। सर्वत्र तत्तद्देशे गत्वा तथा ज्ञातव्यमिति न, एकं दृष्ट्वा तद् तथैव भवति इति वक्तुं शक्यते सामान्यतः। कुतः? वसन्तकालः आगतः, वसन्तकाले आम्रवृक्षाणां पुष्पाणि भवन्ति, आम्रवृक्षेषु तदा पुष्पाणि दृश्यन्ते। अस्माकं गृहे तथा दृष्टम्, अन्यत्रापि तथैव भवेत् इति साक्षादेव ज्ञास्यामः। यद् सर्वं सामान्यतो अनुमानम् चकारेण एतादृशानि अनुमानानि यानि भवन्ति तानि सर्वाणि गृह्यन्ते सामान्यतो दृष्टमिति। एवम् अनुमानस्य प्रकारः, अनुमानलक्षणं च उक्तम्। अस्य विस्तारः तर्कसङ्ग्रहादिषु अनुमानखण्डे सर्वत्र द्रष्टव्यम्। अग्रेपि किञ्चित् विचारः तत्र तत्र आगच्छति। यथा वयं निग्रहस्थानजाति आदीनां विचारं कुर्मः अन्ते, तत्रापि पुनः अस्मिन् विषये विचारः भवति। प्रत्येकम् अनुमानस्य तदा हेत्वाभासाः सन्ति, हेत्वाभासानां जातिनिग्रहस्थानानां विचारकाले तथा अनुमानविषये भवति। एतेषां नैयायिकानाम् अनुमानमेव मुख्यं प्रमाणं। यद्यपि 4 प्रमाणानि सन्ति, किन्तु तेष्वपि अनुमानमेव मुख्यं प्रमाणमिति अस्ति। अतः अनुमानस्य विस्तारः एव सर्वत्र दृश्यते तेषां शास्त्रेषु। ततःपरं तृतीयं प्रमाणं भवति उपमानम्। प्रसिद्धसाधर्म्यात् साध्यसाधनम् उपमानम्। प्रसिद्धस्य इत्युक्ते सम्यक् ज्ञातस्य इत्यर्थः। मया सम्यक् ज्ञातः स एव प्रसिद्धः। प्रसिद्धस्य सम्यक् ज्ञातस्य साधर्म्यात् समानधर्मात्, साधर्म्यात् साध्यसाधनं, साध्यस्य इष्टस्य ज्ञातुम् इष्टस्य साधनं सिद्धिः। एवं प्रसिद्धसाधर्म्येण साध्यस्य इष्टस्य साधनं येन भवति तद् उपमानमित्युच्यते। अत्रापि पूर्वं ज्ञानम् आवश्यकम्, अतः प्रत्यक्षेण ज्ञानम् आवश्यकं, स्पष्टज्ञानं पूर्वम् आवश्यकम्। अनुमानेपि तथैव व्याप्तिज्ञानम् आवश्यकम्।
अत्रापि प्रसिद्धा पूर्वं ज्ञानम् आवश्यकम् अनन्तरं ततः भवति इति प्रसिद्ध साधर्म्यात् साध्य साधनम् अत्र पूर्वं यथा तत्र दृष्टान्तः दत्तः तर्कसङ्ग्रहे कः दृष्टान्तः गोसदृशो गवयः इति गोसदृशो गवयः स बालकः गवयपदार्थं न जानाति गवयः इति कः पशुः इति स न जानाति किमिति न जानाति एकेन आप्तेन उक्तं तस्य गुरुणा वा उक्तं गो सदृशः भवति गवयः गवयपदवाच्यः अर्थः कथं भवति गो सदृशः भवति गां जानाति सः सम्यक् जानाति प्रसिद्धज्ञानमस्ति तस्य गोज्ञानं तो गोज्ञानं तस्य अस्ति इत्यतः गवा सादृश्यं दर्शयित्वा वाक्य उच्चारणं करोति सः आप्तः अतः पूर्वं तस्य वाक्यार्थबोधः भवति वाक्यार्थबोधः कः तेन आप्तेन उक्तं वाक्यं स्मृत्वा गोसदृशो गवयः इति वारं वारं श्रुत्वा तस्य ज्ञानं भवति गवयपदार्थवाच्यः कथं गोसदृशः भवति इति ज्ञायते अनन्तरं वाक्यार्थबोधानन्तरं तद्विषये संस्कारः अपि जातः पुनः पुनः विचारेण संस्कारः जातः अनन्तरं सः स्मरति गवयपदार्थवाच्यः गोसदृशः भवति इति स्मरति तद् स्मृत्वा यत्र गवयपददर्शनं भवति गवयपदार्थदर्शनं भवति तत्र गच्छति तत्र तस्य अवसरः लब्धः तत्र गन्तुं तदैव अरण्ये वा उपारण्यं वा गत्वा तत्र तं पशुं तथा पश्यति तथा गवयपदार्थं पश्यति दृष्ट्वा प्रसिद्ध साधर्म्येण गोसदृशो गवयः इत्युक्तं खलु तस्य स्मरणेन अन्यत् किमपि न करोति सः तस्य स्मरणमेव अलं भवति स्मरणेन तद् तं पदार्थं दृष्ट्वा वाक्यार्थस्मरणं कृत्वा परिचायकधर्मसादृश्यात् तस्य तथैव ज्ञानं भवति अयं पशुः अयं पदार्थः गवयपदवाच्यः कुतः अयं गोसदृशः वर्तते इत्येव उपमानं सामान्येन सर्वेषां भवति तत्र अनायासेन भवति तत्र प्रवृत्तिः तादृशी प्रवृत्तिः न आवश्यकी अनन्तरम् आप्तोपदेशः आप्तोपदेशशब्दः आप्तः आप्तः कः यथार्थवक्ता आप्तः यथार्थः कः यथार्थमिति किम् अर्थम् अनधिक्रम्य यथार्थम् यथा अर्थः भवति तथैव यः वदति सः आप्तः ज्ञातस्य अर्थस्य परिवर्तनं न करोति अत्र किमपि न योजयति यथा ज्ञातं तथैव वदति यथार्थवक्ता तस्य लक्षणादिकमपि उक्तमस्ति अन्यत्र आप्तस्य उपदेशः आप्तोपदेशः अत्र आप्तेषु गुरवः भवन्ति मार्गदर्शकाः भवन्ति एवमेव वेदशास्त्रादिकं सर्वं भवति आप्तानां ऋषीणां वचनत्वात् आप्तोक्तिः भवति अतः आप्तोपदेशः शब्दः अत्र क्रमः कः शब्दज्ञानं कथं भवति इदानीं भवन्तः शब्दं शृण्वन्तः सन्ति शब्दज्ञानं कथं भवति शक्तिग्रह इत्युक्ते पदज्ञानं प्रथमं भवति पदज्ञानार्थं शक्तिग्रह आवश्यकः शक्तिग्रह व्याकरणोपमान कोशाप्तवाक्यात्
व्यवहारतश्च वाक्यस्य शेषाद् विवृतेर्वदन्ति सान्निध्यत सिद्धपदस्य धीराः इति एका कारिका अस्ति तत्र न्यायसिद्धान्तमुक्तावल्या तत्र अस्ति शक्तिग्रहः एवं भवति इति कोश आप्तवाक्यात् व्याकरणात् सान्निध्यता सिद्धपदस्य सान्निध्यता इत्यादि क्रमेण भवति तद् शक्तिग्रहण अनन्तरं शक्तिग्रहणं कथमपि ज्ञात्वा अद्यत्वे कुत्र भवति शक्तिग्रहणं सर्वं मोबैल् मध्ये भवति तद् कोशाब्दवाक्य इत्यादिकम् आवश्यकं न किमपि ज्ञातुमिच्छति त्वरितमेव पश्यन्तु तत्र शक्तिग्रहः एतद् श्लोकं सुदीर्घश्लोकः अस्ति तावद् आवश्यकं न तत्र साध्य एव भवति इदं पदज्ञानं प्रथमं जायते पदज्ञानं तत्तद् पदानाम् अर्थः तद् ज्ञानं पदज्ञानमिति उच्यते तस्यैव नाम शक्तिग्रहः इति घटशब्दस्य शक्तिग्रहः कुत्र वर्तते कस्मिन् पदार्थे वर्तते इति ज्ञानन्ति पदज्ञानं प्रथमं ततः परं पदार्थस्मरणं पदज्ञानं पदं सम्यक् श्रुत्वा तस्य अर्थज्ञानेन शक्तिग्रहणेन पदार्थस्मरणं भवति पदज्ञानानन्तरं पदार्थस्मरणं पदार्थस्मरणस्यैव नाम वृत्तिज्ञानमिति तादृश पदज्ञान अनुकूला वृत्तिर्जायते मनसि श्रूयमाणा पद ज्ञान अनुकूला वृत्ति अथवा ज्ञानमेव वृत्तिरस्तु श्रूयमाण पद ज्ञान अनुकूला वृत्ति मनसि जायते स्मरणं पूर्वमस्ति चेत् आगच्छति न चेत् न भवति श्रुत्वैव न आगच्छति पूर्वं शक्तिग्रहः आवश्यकः साक्षात् अभिनयेन शक्तिग्रहः आवश्यकः पुस्तकम् इत्युक्ते न ज्ञातुं शक्यते किं कर्तव्यम् इदं पुस्तकमस्ति पश्यतु इति बाल्यावस्थायां तथैव भवति पुस्तकं किम् इदं पुस्तकं तव हस्ते किमस्ति एतदस्ति एतदस्ति इति एतदेतद् ज्ञात्वा तत्र सम्बन्धं कृत्वा पदज्ञानं भवति तस्य स्मरणं तस्य मनसि वर्तते एवं पदज्ञानं भवति पदज्ञानं पदार्थस्मरणम् एवं पुनः वाक्यं चेत् वाक्यार्थस्मरणं वाक्यार्थज्ञानं वाक्यार्थज्ञानानन्तरं वाक्यबोधः शब्दः एकः शब्दश्चेत् शब्दबोधः इति एवं पदार्थज्ञानं पदार्थस्मरणं वृत्तिज्ञानं वाक्यार्थज्ञानम् इति भवति वाक्यं चेत् एवं आप्तो उपदेशः शब्दः उपदेशकः इत्युक्ते उच्चारणं स्पष्ट उच्चारणमेव उपदेशः गुरूणाम् उच्चारणं गुरुपरम्परया इदं शब्दलक्षणं भवति स द्विविधः सूत्रमस्ति स द्विविधो दृष्टा दृष्टार्थत्वात् द्विविधो दृष्टादृष्टार्थत्वात् सः शब्दः द्विविधः द्विप्रकारः भवति दृष्टार्थः अदृष्टार्थः इति दृष्टार्थः अदृष्टार्थः किमर्थम् इदम् उच्यते अत्र भाष्ये उक्तं न्यायभाष्य कस्य अस्ति वात्स्यायनकृत न्यायभाष्य एवमेव स्मरामः मध्ये मध्ये तो वात्स्यायनकृत न्यायभाष्ये एवमस्ति दृष्टा अदृष्टार्थत्वात् किमर्थम् उच्यते अस्य सूत्रस्य प्रयोजनं किं पूर्वमेव ज्ञातं स्पष्टमस्ति आप्तोपदेशः शब्दः इति तद्दृष्टार्थे एव भवति दृष्टार्थे एव भवतु अदृष्टार्थ इति किं प्रयोजनम् इति प्रश्नः कृतः दृष्टार्थमेव स्वीकुर्मः न अदृष्टार्थं यद् दृश्यते तदस्ति यद् न दृश्यते तद् नास्ति इत्येव भौतिकवादिनां मतम् अतः तन्निराकरणाय अत्र उच्यते शब्दज्ञाने दृष्टार्थः भवति एव दृष्टार्थः इति व्यावहारिकः भवति किन्तु अदृष्टार्थोऽपि भवति अदृष्टप्रयोजनायापि शब्दप्रयोगः भवति एव
अत्र भाष्यमुच्यते एवं स न मन्येत दृष्टार्थ एव आप्तोपदेशः प्रमाणम् दृष्टार्थे एव प्रमाणमिति न मन्येत कश्चन केवलं दृष्टार्थे एव आप्तप्रमाणमिति न मन्येत अपि तु अर्थस्य अवधारणात् अदृष्टे अदृष्टार्थोऽपि प्रमाणम् अर्थस्य अवधारणात् दृष्टार्थे तु अर्थस्य अवधारणं भवति अवधारणम् इत्युक्ते निश्चयः भवति पुस्तकम् इत्युक्ते पुस्तकज्ञानं भवति पुस्तकग्रहणं भवति पुस्तकं पठितुमपि पारयामः तत्र व्यवहारः स्पष्टं दृश्यते किन्तु स्वर्गः अस्ति इत्युक्ते स्वर्गं गन्तुं शक्यते वा गन्तुं शक्यते किन्तु कोऽपि न गतः अथवा गत्वा आगतः कश्चन अत्र न विद्यते अस्मासु नास्ति अहं ततः स्वर्गात् आगमिष्यामि इति कोऽपि न वदति अतः तत्र संशयः जायेत तत्रैव उच्यते अदृष्टार्थस्य अर्थस्य अनवधारणात् स्वर्गः अस्ति नरकः अस्ति इत्यादि उक्ते अर्थः अस्ति वा न वा स विषयः अस्ति वा न वा इति न जानीमः इदानीं स्वर्गशब्दः प्रयुज्यते स्वर्गशब्दस्य व्यवहारे उपयोगः वर्तते वा न वा कुत्रापि व्यवहारे उपयोगः न वर्तते कश्चन तस्य भवनस्य नाम करोति स्वर्गमिति तथा चेत् भवनस्य नाम भवति स्वर्गं किन्तु तथा नास्ति व्यवहारे उपयोगः तस्य पदस्य नास्ति नरकशब्दस्य स्वर्गशब्दस्य किन्तु पदप्रयोगः भवति खलु पदप्रयोगः भवति चेत् वैयाकरणानां नैयायिकानां सर्वेषाम् अयं राद्धान्तः यदि पदप्रयोगः भवति अर्थेन भवितव्यं निरर्थकः पदप्रयोगः न भवत्येव अतः स्वर्गपदप्रयोगः कृतः स्वर्गः नास्ति चेत् किं कर्तुं शक्यते तेनापि अवधारितुं न शक्यते अतः तत्र भाष्ये उक्तं तथा नास्ति अदृष्टार्थोऽपि प्रमाणम् कुतः अर्थस्य अनुमानात् तादृश अर्थः अस्ति इति अनुमीयते अनुमातुं शक्यते कुतः शास्त्रे उक्तत्वादेव शास्त्रवचनादेव अनुमातुं शक्यते लौकिकदृष्टान्तम् एकं स्वीकृत्य शास्त्रे उक्तत्वेन अनुमीयते तेन प्रमाणवचनं भवति अदृष्टार्थवचनान्यपि प्रमाणान्येव भवन्ति इति एवं सद्विधः दृष्टार्थः अदृष्टार्थश्च इति शब्दभेदे तथा उक्तम् एतावत्पर्यन्तं प्रमाणविचारः समाप्तः अतः परं प्रमेयविचारः आरभ्यते प्रमाणप्रमेय संशय प्रयोजन इति सूत्रमस्ति द्वितीयं प्रमेयविचारः तद् श्वः दृष्टा स्मः अद्य तु अत्रैव समाप्यते विलम्बाद् आरब्धं किन्तु काले समाप्यते इति अस्ति नारायण ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्री गुरुभ्यो नमः हरिः ॐ नारायण।